नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सु सदः कृतम् तेभ्यः सर्पेभ्यो नमः या इषवो यातु धानानाम् ये वा वनस्पतिगुम्रनो ये वा वटेषु शेरते तेभ्यः सर्पेभ्यो नमः इदगुम् सर्पेभ्यो हविरस्तु जुष्टम् आश्रेषा येषामनुयन्ति चेतः ये अन्तरिक्षम् पृथिवीम् क्षयन्ति तेन सर्पासो हवमागमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दिवम् देवीमनुसञ्चरन्ति येषामाश्रेषा अनुयन्ति कामम् तेभ्यः